श्रीगणेशाय नमः प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तामासं स्मरे नित्यं नित्यम् कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादश एतानि नामानि निसन्द्यं यः पटे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लपते विद्या धनाधी लपते धनं लपते पुत्रा लपते गतिं जपे गणपतिस्तोत्रं षण्मिर्मासे फलं लभे संवत्सरेण सिद्धिं च लभते नाथसंशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनानां श्रीगणपतिस्तोत्रं सम्पूर्णम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि तमेव तो केवलम हर्तासि तमेव तो केवलम धर्तासि तमेव तो सर्वम खलविदम ब्रह्मासि तुम तो साक्षात् आत्मासि नित्यम वृतम वचनी सत्यम वचनी अवत्वम माम अववक्तारम अवश्रोतारम अवदातारम अवधातारम अवानुचा नमवशिष्यम अवपश्चात्तार्त अवपुरस्तार्त अवोत्तरात्तार्त अवदक्षिणात्तार्त अवजोर्ध्वात्तार्त अवाधरात्तार्त सर्वतो माम पाहि पाहि समन्तात् तुम वाङ्मय स्तम चिन्मय तुम आनंदमय स्तम ब्रह्ममय तुम प्रत्यक्षम ब्रह्मासि तुम ज्ञानमयो विज्ञानमयोसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं त्वय लेमेशति सर्वं जगदिदं त्वय प्रत्येति तम्भु विलापो निलो निलो नवः तम चक्वाय वात्पदानि तुम गुणत्रयादीत तुम अवस्थात्रयादीत तुम देहत्रयादीत तुम कालत्रयादीत तुम मूलाधार स्थितोसि नित्यम तुम शक्तित्रयात्मक तुम योगिनो ध्यान्ति नित्यम तुम ब्रह्मा तुम विष्णुस्तम रुद्रस्तम इंद्रस्तम अग्निस्तम वायुस्तम सूर्यस्तम चंद्रमास्तम ब्रह्म भूर्भुवस्वरो गणादि पूर्व वर्णानि तन्नंतरम अनुस्वार पदतरः अर्धेन्दुंसितं तारेण रुद्धम् एकत्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संवितासन्धिः सैषा गणेशविद्या गणकऋषिः निजृद्गायत्री छन्दः गणपतिर्देवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तीप्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यौ नित्यं स योगी योगिनां वरः ನಮೋ ಗ್ರಾತಪತೇ ನಮೋ ಗಣಪತೇ ನಮಃ ಪ್ರಮತಪತೇ ನಮಸ್ತೆ ಶ್ರೀ ವರದ ಶುಭಸುತೀವರದಮೂರ್ತ ನಮಃ ಓಂಕದಂಧ ವಿಮೇ ವಕ್ರಯ ಧೀಮಹಿ ತನ್ನೋ ದಂತಿ ವಿಘ್ನಾಚಿ नुर्वी पूर्वी प्रेम कृपादयाची सर्वाङ्गी सुन्दर उटिशेन्दुरा कण्ठे थके माताफला जय देव जय देव जय मङ्गलमूर्ति हो श्रीमङ्गलमूर्ति दर्शन मात्रे मन कामना पूर्ति जय देव जयदेव रत्नकचितहराज गौरी कुमरा चन्दनाची ऊटी कुङ्कुमकेश्वरा हिरे जरमुकुटशोभतो वरा रुञ्झुणते नूपुरे चरणी धागरिया जय देव जय देव जय देव जय देव जय मात्रे मना मन पूर्ति जय देव जयदेव परिवर ताम्बरपरिवरवन्दना सरलसोण्डवक्रतुण्ड त्रिनयना दासरामापाहि सजना संकष्टि पावावे निर्वाणी रक्षावे सुरवर वंदना जय देव जय देव जय देव जय देव जय मंगल मङ्गलमूर्ति दर्शन मात्रे मन कामना कामनापूर्ति जय देव जय देव, देव। लोटांगन घालिन लोटाङ्गणवीन जरणाडोळ्या पाहिन रूप तुझे ಪ್ರೇಮ ಆಲಿಂಗಣ ಆನಂದೆ ಪೂಜೆ ಓವಾಳಿ ನಮನೆ ನಮ ತಮೇವ ತಮೇವ ಬಂಧು ಚಕಾ ತಮೇವ ತಮೇ ತಮೇವ ತಮೇ ಸರ್ವ ಮಮ ದೇವೇವ गायनवाशा से पुरात्म प्रकृतिस्वभा कौमी यज्ञ सकल पर नारायणा दि समर्पयामी अचुत केशव राम नारायण कृष्णदामोदरम वासुदेव हरे श्रीधर माधव गोपीकावल जानकीनायक रामचंद्रम भजे हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्रीगणेशाय नमः ॐ यज्ञेन देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य जन्त्र यत्र कुर्वे देवाः ॐ राजाधिराजाय प्रसिंहसाहिने नमो वै शवनाय कुर्महि समे कामानकामकामाय वैहं कामेश्वरो वै शवनो दधातु कुबेराय वैशवनाया महाराजाय नमः महा, ॐ स्वस्ति साम्राज्यं भोजं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराजमाधिपत्यमयं समन्तपर्या एष्यात् सार्वभौमः सार्वायुष आन्तादापरार्धात् पृथिवी समुद्रपर्यन्ताया एकरा इति तदपि शश्लूको भिगितो मरुतः परिवेष्टारो मरुतस्यावसङ्गृहे आवेक्षित काम प्रेर विश्वे देवा सभा श्री गणेशा नम श्री सचिदाननंद सद्गु साईनाथ महाराज की जय